अद्वैतवेदान्तशास्त्रे ब्रह्मसूत्रभाष्ये विचारः भविष्यति. कृपाविश्वनाथशास्त्रिणः आरभन्ते. कालस्तु अर्धहोरात्मकः भवति. न्यूनेतरमार्गपर्याप्तसहितः अर्धहोरात्मकः कालः दया अनुगृह्णन्तु. गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः. विमलपटी कमलकुटी पुस्तकरुद्राक्षशस्तहस्तपुटी कामाक्षि पक्ष्मलाक्षि कलितविपञ्ची विभासि वैरिञ्ची. सभां विद्वद्विभूषिताम् अभिवन्द्य अहं यथाशक्ति न विलक्षणत्वाधिकरणम् अधिकृत्य किञ्चित् वक्तुमिच्छामि. भगवता बादरायणेन प्रणीतायां शारीरिकमीमांसायां द्वितीयाध्यायस्य प्रथमे पादे तृतीयमिदमधिकरणं न विलक्षणत्वात् अस्य तथात्वञ्च शब्दात् इत्यादिभिः अष्टभिः सूत्रैर्घटितम्. अस्मिन् अधिकरणे ब्रह्मप्रपञ्चयोः यः कार्यकारणभावः सः पूर्वं प्रतिपादितः अस्ति बहुषु अधिकरणेषु. जन्माद्यस्य यतः इत्यस्मिन् अधिकरणे कारणत्वेन चाकाशादिषु यथा व्यपदिष्टोक्तोहे इत्यस्मिन् अधिकरणे प्रकृतिश्च प्रतिज्ञादृष्टान्तानुरोधात् इत्यस्मिन् अधिकरणे च कार्यकारणभावः यः प्रतिपादितः सः न सङ्गच्छते इति तर्कावष्टम्भः विचारः क्रियते. अयञ्च पादः स्मृतिन्यायविरोधपरिहारार्थम् आरब्धः. तत्रादौ आद्येन अधिकरणद्वयेन स्मृत्यधिकरणेन एवं योगाधिकरणेन च एतेन स्मृतिपूर्वकः यः पक्षः अस्ति सः वेदमूलकश्चेत् प्रमाणं भवितुमर्हति. वेदमूलको न भवति चेत् तर्हि वेदविरुद्धार्थग्राहित्वाद् अप्रमाणम् इति पूर्वं स्थापितम्. इतः परम् अधिकरणेषु वर्तते किन्तु विशिष्य अत्र स्थापितं स्मृत्यवकाशदोषप्रसङ्गे विरोधस्तु समन्वयस्य आशङ्क्यते. आशङ्कितस्य विरोधस्य परिहारः पूर्वेण अधिकरणद्वयेन कृतः. तेन समन्वयः स्थापितः. इतः परं तु अनुमानपूर्वकं यः आक्षेपः क्रियते अथवा अनुमानरूपः यः आक्षेपः क्रियते तस्य अनुमानस्य निराकरणं कर्तव्यम्. अनुमानशब्देन तर्कः उपलक्षणीयः. तर्कनिमित्तः यः आक्षेपः सः परिह्रियते. तर्हि पूर्वं
कथं तर्केणैव परिहर्तव्यः इत्युपे आनेतव्यं। पूर्वं तु वेदमूलिका स्मृतिः, अतः वेदविरुद्धत्वे सा न प्रमाणम् इत्युक्तं। यदिदानीम् अनुमानम् उपपक्षे युक्तिः प्रदर्श्यते, तदनुमानं तु न वेदमूलकम्। अनुमानसामान्यस्यैव वेदमूलकत्वं न प्रसक्तम्, अपि तु लोकसिद्धव्याप्तिपक्षधर्मतामूलकत्वमेव। वेदस्य अस्य च उपजीव्योपजीवकभावः नास्ति, अतः मूलस्य विरोधे सत्यपि इदम् अनुमानं प्रवर्तितुं शक्नोति इत्यतः अनुमाने प्रवृत्ते तेन अनुमानेन विरोधात् समन्वयः एव अन्यथा कर्तव्यः इति आक्षेपं कृत्वा इतः परम् अनुमानस्यैव दोषणं पृथक् कर्तव्यं वेदमाश्रित्य इत्यपेक्षया। सापि अभ्युच्चययुक्तिरस्त्येव, यथाशब्दमेव विषयः ग्राह्यः इति अस्ति एव, अनुमानस्यापि निराकरणं कर्तव्यम् इति इतः परं ग्रन्थारम्भः। तत्रापि विशिष्य अस्य अधिकरणस्य तु दृष्टान्तसङ्गतिः पूर्वेण अधिकरणेन, स्मृत्यधिकरणेनैव सङ्गतिः। तत्र स्मृत्यधिकरणे वेदविरुद्धार्थग्राहिस्मृतिः तद्विलक्षणार्थग्राहित्वात् अप्रमाणम् इत्युक्तम्। एवञ्च विलक्षणत्वे एकरूपता नास्ति इति तत्र स्थापितम्। तद्दृष्टान्तेनैव अत्रापि ब्रह्मविलक्षणं जगत् ब्रह्मकार्यं न भवति इति दृष्टान्तसङ्गत्या आक्षेपः क्रियते इति कृत्वा तथा कथञ्चित् दृष्टान्तसङ्गतिः अत्र दृष्टान्तसङ्गतिः सामान्यतः न भवति, परन्तु विलक्षणत्वम् इत्यस्मिन् अंशे दृष्टान्तत्वमादाय विलक्षणत्वात् तत्र श्रुतिस्मृत्योः एकतरस्य अप्रामाण्यं यथा उक्तं तथैव अत्रापि विलक्षणत्वादेव ब्रह्मकार्यत्वं प्रपञ्चस्य मा भूत् इति दृष्टान्तसङ्गत्या आक्षेपः। ततश्च अयं पूर्वपक्षः इति फलति यद् ब्रह्मप्रकृतिकं जगत् न भवितुमर्हति, कुतः विलक्षणत्वात्। ब्रह्म च सत्यं ज्ञानमनन्तं ब्रह्म इत्यादिषु चेतनं श्रूयते, जगच्च तद्विलक्षणम् अचेतनं परिदृश्यते। जगत् ब्रह्म च निष्कळं निष्क्रियं शान्तम् इत्यादि श्रुत्या शुद्धं श्रूयते, जगच्च प्रीतिपरितापविषादादिहेतुत्वेन सुखदुःखमोहात्मकत्वेन च अशुद्धं परिदृश्यते। एवं शब्दादिहीनं ब्रह्म अशब्दमस्पर्शमरूपं व्ययम् इत्यादिभिः वाक्यैः श्रूयते, अत्र तु शब्दादिमत् जगत् परिदृश्यते। एवञ्च श्रूयते परिदृश्यते इत्यनयोः वैलक्षण्यात् श्रूयमाणस्य परिदृश्यमाणस्य च वैलक्षण्यात् अनयोः कार्यकारणभावः न भवितुमर्हति। यदुक्तं चेतनं ब्रह्म जगदुपादानम् इति तन्न, कुतः विलक्षणत्वात् अस्य विकारस्य पृथिव्यादेः ब्रह्मणः इति प्रथमसूत्रभागार्थः। विलक्षणत्वात् इति चेत् तर्हि किम् अनुमानेन अत्र स्थापयितुम् इष्टम् इति शङ्कायां ब्रह्म जगत्प्रकृतिर्न भवति तदननुगतस्वभावत्वात्, यत् यत्र अननुगतस्वभावं न तत् तस्य प्रकृतिः, यथा सुवर्णं पटस्य अथवा घटादेः। एवं जगत् ब्रह्मप्रकृतिकं न भवति, कुतः तत्स्वभावेन चैतन्येन अननुगतत्वात्, चैतन्यस्वभावेन अननुगतत्वात्। वयं तुल्यमेव जगत् ब्रह्मचेतनस्वभावः तत्स्वभावेन चैतन्येन अननुगतत्वात्। यत् यत्स्वभावेन अनुगतं न तत् तस्य तत्प्रकृतिकं, यथा सुवर्णप्रकृतिकं न भवति घटः इति सामान्यतो दृष्टानुमानेन अत्र ब्रह्म जगत्प्रकृतिर्न भवति, जगद्वा ब्रह्मप्रकृतिकं न भवति इति अनुमानेन स्थापयितुं शक्यते। अस्य च अनुमानस्य विरोधी यः वेदभागः तस्य उपजीव्योपजीवकभावाभावादनयोः विरोध एव नास्ति, विरोधाभावे लोकसिद्धेन अनेन अनुमानेन श्रुतेः बाधनं युक्तं, कुतः अनुदृष्टसाम्येन च अदृष्टमर्थं समर्पयन्ति युक्तिः अनुभवस्य सन्निकृष्यते, विप्रकृष्यते तु वेदभागः ऐतिह्यमात्रेण अर्थावबोधनात् इति कृत्वा अनयोर्मध्ये युक्तेरेव प्रावल्यं युक्तम्। तेन च प्राबल्येन अनुमानेन यः स्थिरीकृतः विषयः स एव भवति, एवञ्च ब्रह्म जगत्प्रकृतिर्न भवति इति सिद्ध्यति। जगत्प्रकृतिर्न भवति चेत् तर्हि विषयद्वयमागच्छति, एकं तु प्रकृतिः कश्चित्
अन्वेष्टव्य एव पदार्थो भविष्यति सः पदार्थः प्रधानादिरूप एव वक्तव्यः स्वरूपत्वात् अनया एव रीत्या इति कृत्वा प्रधानस्य प्रकृतित्वेन लाभः इत्येको विषयः द्वितीयस्तु अस्य जगदुपादानत्वाभावे पूर्वोक्तस्य जन्मान्त्यधिकरणलक्षण जन्मान्त्यधिकरणलक्षितस्य लक्षणस्य अभावात् परम्परया तत्र समन्वयोऽपि वेदान्तानां न सिद्ध्यति इति विषयः द्वितीयोऽपि भवति ततश्च यः समन्वयः वेदान्तानां सः बाध्यते इति पूर्वपक्षपर्यन्तं गच्छति तर्हि एवं भवतु श्रुत्या ब्रह्मणः जगत्कारणत्वं प्रतिपादितम् तर्हि तद्बलेनैव सर्वस्यापि जगतः चेतनत्वं भवतु श्रुत्या ब्रह्मणः जगत्कारणत्वं प्रतिपादितं चेत् कार्यकारणयोः स्वभाव अनुगतत्व स्वभाव अनुगतत्वरूपयुक्त्यैव सर्वं जगत् चेतनं भवतु चेतनं भवति चेत् तर्हि इदानीम् उक्तः दोषः नास्ति भवतु चेतनं भवति चेत् उक्तः दोषः नास्ति परन्तु युक्तमपि नास्ति यतः सर्वं जगच्चेतनं नावधार्यते इति चेत् अविभावनं चेतनस्य चैतन्यस्य यथा चेतनस्वभावानामपि आत्मनां स्वापमूर्छाद्यवस्थासु चैतन्यं न विभाव्यते स्पष्टं तथैव अत्रापि न विभावयिष्यते कुतः अवस्थाविशेषे यत्र अवस्थाविशेषे तत्र यथा चैतन्य अविभावनं युज्यते एवम् अत्र परिणामविशेषत्वादेव चैतन्यस्य अविभावनं युज्येत अतः चैतन्यस्य सर्वत्र अनुगतिरस्ति इत्येव भवतु इति चेत् तर्हि भवतु चैतन्यस्य अनुगमनं भवतु नाम तथापि शुद्धत्वाशुद्धत्वरूपं वैलक्षण्यम् एवं शब्दादिमत्त्वं शब्दादिहीनत्वम् इति वैलक्षण्यं तु तथैव अस्ति तावदापि वैलक्षण्यम् एकांशेन परिहर्तुं शक्यते अपरांशद्वयेन तु वैलक्षण्यमस्त्येव अतः विलक्षणत्वात् नेदं ब्रह्म जगतः प्रकृतिः इति तु अस्त्येव इदानीमपि इति प्रथमम् एकं पूर्वपक्षेण समाधानम् अथ च तादृशमपि नास्ति इत्याह विद्यमानमपि चैतन्यं न विभाव्यते इत्यनेन किम् उद्दिष्टं तत्र एतदुद्दिष्टं स्यात् मूर्छावस्थायां तु विषयस्यैव कस्यचिदपि प्रतिभासो न भवति कस्यचिदपि प्रतिभासो न भवति प्रकाशनं न भवति चैतन्यस्य यत् कार्यं प्रकाशनं न भवति सुप्त्यवस्थायां तु यद्यपि सुखादेः अभिव्यक्तिरस्ति परन्तु अन्येषाम् अभिव्यक्तिर्नास्ति तत्रापि जागरूकतया विस्पष्टम् अप्रतिभाना इत्येव पूर्वपक्षिणापि उच्यते श्वासः भवति चेतनकार्यैः यदा ज्ञायेत एवमस्ति सुप्त्यवस्थायां तु श्वासादिकं नास्त्येव परेषां भ्रममात्रम् इत्यपि कश्चित् पक्षः वर्तते क्रियादिकं नास्त्येव इति सर्वस्य सुषुप्त्यवस्थायां सर्वस्यापि प्रपञ्चस्य लये वक्तव्ये ब्रह्मण्येव लये उक्ते ततः परं यः प्रश्वासादिकं परेण दृश्यते तद्भ्रममात्रम् इत्यपि अस्ति कश्चित् अथवा प्राणशक्तिविशिष्टस्य इति वर्तते इति पक्षद्वयं परिभाषायां प्रतिपादितं कलाप्रलयाधिकरणे अन्यत्र अन्यत्र च प्रतिपादितम् अस्ति एवं भवतु वादमात्रेण विषयः अन्यथा न भवति खलु श्रुतिप्रतिपाद्यः चैतन्यपदेन ज्ञानमेव ग्राह्यम् एवञ्च विषयप्रकाशः न भवति इति वक्तव्यम् अन्यत् सर्वम् इदानीं नास्ति विषय कुतः किम् आक्षेत्र अभिप्रेतं यदि चेतनात् जगज्जायेत तर्हि चेतनं यथा स्वप्रकाशं स्यात् तथैव इदमपि भवेदिति खलु सर्वदा प्रकाशकार्यं भवेदित्येव खलु आक्षेत्र आक्षेप्तव्यं तत् कुतो न भवति अविभावनात् परिणामविशेषे अविभावनं भविष्यति एवञ्च प्रकाशकार्यमात्रमेव आक्षेप्तव्यं प्रकाशकार्यं न भवति विषयप्रकाशस्तु सुषुप्तौ एवं मूर्छायां च न भवति इति प्रसिद्धम् अतः तावद् दृष्टान्तं तावता साम्यम्
सामान्यम् इदानीं व्यासे लिखितुं न शक्यते. तर्हि अविभावनं भवतु इति शङ्कायाम् इदमपि न सम्भवति इत्याह भगवान् सूत्रकारः तथात्वञ्च शब्दात् इति. तथात्वञ्च प्रकृतिविलक्षणत्वञ्च शब्दादवगम्यते. विज्ञानञ्च अविज्ञानञ्च इति अत्र विभागे इयं श्रुतिः कस्यचित् विभागस्य चेतनत्वं कस्यचित् विभागस्य अचेतनत्वञ्च ब्रवीति. यदि चेतनत्वं सर्वस्यापि जगतः तर्हि अविज्ञानञ्च इति न वक्तव्यं स्यात्. अतः विलक्षणत्वं स्पष्टं प्रतिपादयति अस्मात् श्रुतिः. तस्मात् विलक्षणयोरेव अनयोः कार्यकारणभावो नास्ति इत्येव पर्यवस्यति इति पूर्वपक्षः. पूर्वपक्षे प्रसक्ते तथा मास्तु क्वचित् अचेतनत्वेन अभिमतानामपि चेतनत्वेन व्यवहारः वर्तते इति कश्चित् पूर्वपक्षः स्यात्. यथा मृदब्रवीत् आपौ ब्रुवन् इत्यादौ तत्तेज ऐक्षत इत्यादौ च चेतनोचितः कश्चित् व्यवहारः अचेतनत्वेन अभिमतेष्वपि दृश्यते. एवञ्च सः दृश्यमानः व्यवहारः चेतनतां गमयति. एवञ्च चेतनकारणकत्वं भवेन्नाम चैतन्यस्य अनुगमोऽपि भवेन्नाम इति शङ्कायां भगवान् सूत्रकारः अभिमानिव्यपदेशस्तु विशेषानुपदिव्याम् इति. अत्र तु पृथिव्यभिमानिनी मृदभिमानिनी एवं तेजाद्यभिमानिनी च काचित् देवता अत्र वदनसंव्यवहारादिषु लक्ष्यते. अभिमानिनः एव व्यपदेशः तु शब्देन आशङ्कामेव अपनुवति. अतः अभिमानिव्यपदेश एव अयं कुतः विशेषानुगतिभ्याम्. विशेषशब्दस्य अर्थद्वयम् अनुगतिशब्दस्य च अर्थद्वयं. विशेषः कार्यकारणयोः विशेषः कश्चिदस्ति चेतनाचेतनत्वेन रूपेण. अतः विशेषस्य सत्त्वात् या मृदिति मृदि व्यवहृतिः चैतन्यस्य सा अन्यादृशी भवेत् अभिमानिव्यपदेशमेव गमयेत् इति एकम्. किञ्च अत्र यत्र मृदब्रवीत् इत्यादि संव्यवहारः लक्ष्यते तत्रैव अचेतनत्वाभिमानं निराकर्तुमेव देवताशब्देन विशेषणमपि क्वचित् दृश्यते. तावा एताः देवताः अहं श्रेयसे व्यूधिरे इत्यादौ देवताशब्देन विशेषणमपि अत्र परिदृश्यते. अतोपि चेतनत्वम् अवगम्यते. अभिमानी अभिमानिनी या देवता तस्या एव अयं व्यवहारः इति लक्ष्यते. किञ्च अनुगतिर्वर्तते. अनुगताश्च देवताः सर्वत्र वर्तन्ते इति श्रुतिप्रसिद्धं. यथा अग्निर्वान् भूत्वा मुखं प्राविशत् इत्यादौ. किञ्च अस्मदादिष्विव व्यवहारः अनुगतः परिदृश्यमानः तत्र चेतनतां गमयति. किञ्च कार्यस्य चैतन्यं नात्र व्यपदिश्यते अपि तु चेतनस्यैव यच्चैतन्यं तदेव व्यपदिश्यते इति गम्यते. अतः अयम् अभिमानिनः एव व्यपदेशः न तु कार्यस्य चैतन्यव्यपदेशः. अतः नानेन चैतन्यं कार्यस्य सिद्ध्यति इति अस्य पूर्वपक्षसूत्रस्य अभिप्रायः. एवं पूर्वपक्षे प्रसक्ते दृश्यते तु इति एकेन सूत्रेण समाधानमः भगवान् सूत्रकारः. यदुक्तं विलक्षणयोरनयोः कार्यकारणभावो नास्ति इति तत्र इदमेव समाधानं यत् दृश्यते लोके विलक्षणयोरपि कार्यकारणभावः इति. यथा अत्यन्तं विलक्षणादेव पुरुषात् केशलोमादीनाम् उत्पत्तिः एवं गोमयादिभ्यः वृश्चिकादीनां वृश्चिकादीनाम् उत्पत्तिः लोके दृश्यते. किञ्च विशिष्य अत्र विवर्तवादे अत्र विलक्षणादेव कार्यस्य उत्पत्तिः कार्यस्य तत्र कल्पितत्वम् इति स्थापनीयम्. अतः तत्रापि कश्चित् दृष्टान्तः दृश्यते. यथा अत्यन्तं विलक्षणे एव शक्तिशकलादौ रजतस्य उत्पत्तिः रजतस्य उत्पत्तिरेव परिदृश्यते. अतः लोके इदं दृश्यते तु इति एकेन समाधाने एकेन सूत्रेण समाधानम् अवोचत्. अत्र यद्यपि विवर्तवादानुसारेण वक्तव्यं कुतः पीतौ तत्त्वप्रसङ्गादसमञ्जसम् इत्यत्र विवादविवर्तवादमाश्रित्यैव लोके परिदृश्यते सर्वम् इत्युक्ते भवतु. इदं दृश्यते तु इति सूत्रशरीरं तु अल्पमस्ति, भाष्यशरीरं महदस्ति, बहु वक्तव्यमस्ति अत्र. तथापि दृश्यते इति दृश्यते तु इत्यनेन एतावदेव विवक्षितं यत् विलक्षणयोरपि कार्यकारणभावः लोकसिद्धः वर्तते. एवञ्च लोकसिद्धं कार्यकारणभावमादाय वयमपि ब्रह्मप्रपञ्चयोः कार्यकारणभावं वक्तुं प्रभवामः इति.
भवतु तावदापि यदि लोकसिद्धं कार्यकारणभावम् आदाय विलक्षणयोः कार्यकारणभावः अभ्युपगम्यते चेत् तर्हि असत्कार्यकालप्रसङ्गः यतः कार्यकारणयोः सारूप्ये सति इदं तत्र कारणे कार्यं पूर्वं कदाचिदवस्थया आसीत् इति वक्तुं शक्यते अत्यन्तयोः विलक्षणयोः यदि कार्यकारणभावः तर्हि तयोः एकात्मकत्वाभावात् कार्यम् उत्पत्तेः प्राक् कारणे आसीत् इति वक्तुमेव न शक्यते ततश्च असत्कार्यवादप्रसङ्गः ततश्च अयमेव असत्कार्यवादप्रसङ्गः कदाचित् असद्वायनमग्र आसीत् इत्यत्र एवं तद्धैकाः रसदेवेनमग्र आसीत् इत्यत्रापि परिदर्शितः स्यात् इति भवति शङ्का तस्यां शङ्कायां सूत्रकारः एव असदिति चेत् न प्रतिषेधमात्रत्वा नाम असत्कार्यवादः अत्र नास्ति असत्कार्यवादः कथं नास्ति इत्युक्तौ विवर्तमानमङ्गीकृत्यैव असत्कार्यवादः परिहर्तव्यः अतः विलक्षणयोरपि अनयोः कार्यकारणभावापन्नयोः असत्कार्यवादः किञ्चित् विवर्तवाद अङ्गीकारेण कार्यस्य कारणे कल्पितत्वमात्र अङ्गीकारेण असत्कार्यवादः इदानीं नापादनीयः यत्रापि च नास्य प्रतिषेधस्य प्रतिषेध्यमस्ति यत्रापि च असत् इति परिदृश्यते असद्वायदमग्र आसीत् असदेवेदमग्र आसीत् इत्यादौ तत्रापि अन्यादृश एव अर्थः वक्तव्यः कुतः असदिति निरात्मकं वस्तु कुत्रापि प्रतिपादयितुं न शक्यते उत्पद्यमानत्वेन इति कृत्वा तत्र प्रतिषेध एव अयं नास्य प्रतिषेधस्य प्रतिषेधः अस्ति असत्कार्यवादः अस्मिन् पक्षे न प्रसज्यते भवतु असत्कार्यवादस्य परिहरणं भवतु तावदापि लयकाले कश्चित् दोषो भवेत् इत्याह पूर्वपक्षे अपीतौ तद्वत्प्रसङ्गादसमञ्जसम् इति अपीतौ अपिशब् अपिपूर्वकः इति लयमः एवञ्च अपीतिः अपीतौ लयकाले तद्वत्प्रसङ्गात् कारणस्यापि कार्यवत्प्रसङ्गात् असमञ्जसम् असमञ्जसम् इदम् औपनिषदं दर्शनम् लयकाले कार्यं कारणम् अपि गच्छति एवञ्च कारणात्मतां लभते इति सत्कार्यवादिनां सर्वेषाम् अभ्युपगति सत्कार्यवाद एव अस्मन्मते इति पूर्वसूत्रेण स्थापितश्च तर्हि लयकाले कारणमपि गच्छत् कार्यं कारणमात्मीयेन धर्मेण दूषयेत् दूषयेत् चेत् किं कार्यकारणस्य शुद्धत्वादिकम् अपगच्छेत् नित्यशुद्धबुद्धमुक्तस्वभावं ब्रह्म इति वक्तुं न शक्यत इति एकं व्याख्यानम् अथवा अपीतौ लयकाले अविभागम् आपद्यमानानां पुनरुत्पादकाले नियमकारणाभावेन अस्मादेव अस्यैव पुनरुत्पत्तिः इति विभागो न स्यात् पूर्वं कारणे कार्यस्य लयः सम्पन्नः सम्पन्नश्चेत् पुनरुत्पत्तिरपेक्षिता पुनरुत्पत्तौ वक्तव्याय अस्मादेव कारणात् अस्यैव कार्यस्य पुनरुत्पत्तिः इति विभागो न स्यात् व्यवस्था न स्यात् नियमकारणाभावात् यथा तन्तवः पटः तन्तुषु लीनः इति मन्यामः लीनश्चेत् तर्हि पुनः यदि उत्पत्तिः स्यात् तन्तुभ्यः पटस्य तर्हि पटस्यैव उत्पत्तिः इति नियमः न स्यात् अतः कारणाभावात् नियमकारणाभावात् इदं तन्तुषु पटेषु च नापाद्यम् अपि तु मूलकारणे एव अपाद्यं दृष्टान्तस्तु अत्र प्रदर्शयितुं शक्यते मूलकारणे सर्वस्यापि कार्यस्य लयप्राप्तौ पुनः विभागेन उत्पत्तिकाले अनेनैव क्रमेण पुनरुत्पत्तिर्भवति अनेन क्रमेण पुनरुत्पत्तिर्न भवति इति वक्तुं न शक्यते अस्मादेव कारणं तु एकमेव मूलकारणे प्रसङ्गः कर्तव्यश्चेत् तर्हि कारणं तु एकमेव तत् कारणात् इदं कार्यम् उत्पद्यते तस्मात् कार्यात् कारणीभूतात् पुनः कार्यान्तरम् इति क्रमो न स्यात् इत्यत्र पर्यवसानं कर्तव्यं अंशवः अंशुभ्यस्तन्तवः तन्तुभ्यः पटः इति वक्तव्ये अंशुष्वेव नियमः नास्ति अंशुषु नियमो नास्ति चेत् पुनस्तन्तुषु तन्तुषु नियमाभावात् पठेति इति आपादनीयम् अथ च तृतीयम् अपीतौ लयकाले सर्वम् अविभागम् अपद्यते चेत् नियमकारणाभावेपि पुनरुत्पत्तिः प्रतिपादनीया नियमकारणाभावेपि पुनरुत्पत्तिः प्रतिपाद्यते चेत् तर्हि मुक्तानामपि पुनरुत्पत्तिप्रसङ्गः
यदि इदं कार्यं लयकालेपि परेण ब्रह्मण विभक्तमेव तिष्ठति तर्हि तस्य कारणत्वमेव नास्ति इति पर्यवसनं भवति। कुतः यत्र अविभागो न यत्र विभाग अविभागो नास्ति यत्र लयो नास्ति न तत्कारणं तत्कारणं न भवति चेत् यः पूर्वोक्तः समन्वयस्य विरोधः सः स्थापितो भविष्यति इति अपीतं तत्तत्प्रसङ्गादसमञ्जसम् इति चतुर्धा करणेन चत्वारः आक्षेपः सम्पूर्णः। तेषु आक्षेपेषु सम्पन्नेषु भगवान् सूत्रकारः अत्रापि एकमेव अः न तु दृष्टान्तभावात् इति अपीतौ तत्तत्प्रसङ्गादसमञ्जसम् इति यदुक्तं तन्नास्ति कुतः दृष्टान्तः वर्तते। यथा कारणमपि गच्छत् कार्यं कारणमात्मीयेन धर्मेण न दूषये इत्यत्र दृष्टान्तः वर्तते। कथं पृथिवीमपि गच्छत् कार्यजातं चतुर्विधं भूतग्रामादिकं तत् पृथिवीमात्मेन आत्मीयेन धर्मेण न दूषयति। यथा घटः मृदम् अपि गच्छन् मृदमात्मीयेन धर्मेण न दूषयति अत्यन्तं भेदः ज्ञायते अनुरूपो। अतः कारणमपि गच्छत् कार्यं कारणमात्मीयेन धर्मेण न दूषयिष्यति। आत्मीयेन धर्मेण दूषयति इत्यस्य कोऽर्थः स्यात् इति चेत् यदि कारणं यदा अपिगच्छति तदापि स्वरूपेण अवतिष्ठेत इति अर्थः स्यात्। आत्मीयेन धर्मेण दूषणं नाम यथा घटे धर्माः सन्ति ते एव धर्माः तत्रापि स्युः इति यदि धर्माः तथैव सन्ति घटस्य तर्हि लयः कथं भविष्यति। अतः इदं नैव आपादयितुं शक्यते सत्कार्यवादेपि वा अन्यत्र वा कारणमपि गच्छत् कार्यं कारणमात्मीयेन धर्मेण दूषयेत् इति आपादयितुं नैव शक्यते। भवतु तव सिद्धान्ते पूर्वं विवर्तवादः प्रतिपादितः अस्ति खलु कारणे कार्यस्य कल्पनामात्रम् इति तत्र तु अयं दोषः अस्ति एव खलु कारणमपि गच्छत् कार्यम् अथवा स्थितिकालेपि कार्यम् इति आगमिष्यति स्थितिकाले वा कारणमात्मीयेन धर्मेण दूषये इति अस्ति खलु इति चेत् तत्रापि भगवान् सूत्रकाराः न तु दृष्टान्तभावात् इति यथा मायावी स्वयं प्रसारितया मायया त्रिषु कालेषु न संस्पृश्यते अवस्तुत्वात् लयः इति केवलं त्रिषु कालेष्वपि न संस्पृश्यते कुतः अवस्तुत्वात् यथा स्वप्नदृक् एकः अवस्थात्रयस्य अवस्तुत्वात् इति कृत्वा दृष्टान्तभावादेव मायायाः एवं स्वप्नदृशश्च दृष्टान्तभावादेव विवर्तवादेपि कालत्रयेपि न केवलं लयकाले अपि तु कालत्रयेपि कार्यकारणयोः संस्पर्शः नास्ति इति तत्र सूत्रभाष्ये अस्यैव निर्णयवाक्यमुक्तं तत्रैवं सति यत्र यदध्यासस्तत्कृतेन दोषेण गुणेन वा अणुमात्रेणापि सः न सम्पद्यते इति अस्यैव निर्णयवाक्यं तत् एवञ्च त्रिष्वपि कालेषु न संस्पृश्यते कुतः अवस्तुत्वादस्य कार्यस्य इति अतः अपीतौ तत्त्वत्प्रसङ्गात् असमञ्जसमिदम् उपनिषदं दर्शनम् इति यदुक्तं तन्न समञ्जसमेव इदम् उपनिषदं दर्शनम्। द्वितीयस्तु आक्षेपः आसीत् यदि सर्वेषामपि तस्मिन्नेव लयः स्यात् तर्हि पुनरुत्पादे नियमकारणाभावात् विभागेन उत्पत्तिर्न स्यात् इति द्वितीयः आक्षेपः आसीत्। सोपि आक्षेपः न भविष्यति कुतः नियमकारणस्य सत्त्वादेव दृष्टान्तभावादेव नियमकारणस्य सत्त्वे दृष्टान्तभावादेव यथा अहरः ब्रह्म गच्छन्त्यः एतं ब्रह्मलोकं न विन्दन्ति इत्यादौ सर्वासामपि प्रजानाम् अहरहः ब्रह्मगमनमुक्तं चेदपि तैः व्याघ्रो वा सिंहो वा मृगो वा वराहो वा इत्यादौ नियमेन तथैव यद्यद्भवन्ति तदा भवन्ति इत्यादौ नियमेन तथैव उत्पत्तेः कारणं श्रावितं न विदुः इत्यत्र अज्ञानं तर्हि नियमकारणं तत्र दृष्टान्ते श्रावितं तस्य दृष्टान्तसिद्धस्य नियमकारणस्य सत्त्वादेव अज्ञानस्य सत्त्वादेव अत्र विभागेन उत्पत्तिः सम्भवति एवञ्च दृष्टान्तभावादेव अत्रापि सुषुप्तेः दृष्टान्तस्य भावादेव नियमकारणमस्ति इति परिज्ञायते। भवतु मुक्तानामपि पुनरुत्पत्तिप्रसङ्गः इति तृतीयः आक्षेपः आसीत् इति चेत् सः इदानीं नैव प्रसक्तिमर्हति यतः नियमकारणं तु अज्ञानमित्युक्तं
तदज्ञानं तेषां नास्ति. अतः अज्ञानं येषाम् अस्ति तेषामेव पुनरुत्पत्तिः, अज्ञानं येषां नास्ति तेषां तु उत्पत्तिर्नास्ति इति तृतीयोपि आक्षेपः परिहृतो भवति. चतुर्थस्तु आक्षेपः अनभ्युपगतत्वादेव त्यक्तव्यः. कुतः कारणकारकार्यस्य कारणे लयो नास्ति इति नैव उक्तम् इति कृत्वा अनभ्युपगमादेव स्वपक्षस्त्यक्तव्यः. अतः अपीतौ तद्वत्प्रसङ्गादसमञ्जसम् इत्यपि नास्ति दृष्टान्तस्य भावादेव इति. तर्हि एतावता किमुक्तं भवति इति भवति प्रश्नः. यतः तेन तु अनुमानं प्रदर्शितं किमिति, ब्रह्म जगत्प्रकृतिर्न भवति तत्र अननगतस्वभावत्वात् इति. किम् अनेन प्रदर्शितं स्यात् इति शङ्कायां यते शारीरिकन्यायसङ्ग्रहकाराः वदन्ति तस्मिन् अनुमाने असिद्धिः. कुतः इति चेत् विज्ञानञ्च विज्ञानञ्च इत्यादौ सत्यञ्च अनन्तञ्च सत्यमभवत् यदि लङ्किञ्च तत् सत्यमित्यादक्षते इत्यादौ च चेतनकारणत्वं सर्वस्यापि अचेतनस्य श्रूयते. सर्वस्यापि अचेतनकारणतत्वं सर्वस्यापि अचेतनस्य तत्कारणकत्वं श्रूयते. तत्कारणकत्वेनैव चैतन्यमपि अवश्यम् अङ्गीकर्तव्यम्. अविभावनमात्रम् अवस्थाविशेषात् यदुक्तं तदेव च स्वीकर्तव्यम्. एवञ्च अत्रापि चैतन्यमस्ति इत्येव आगच्छति. तर्हि चैतन्यस्वभावेन अननुगतत्वात् इति यः दोषः उक्तः सः असिद्धः पक्षे इति एकः दोषः. किञ्च तत् प्रकृतिकं न भवति इति पूर्वमुक्तं विलक्षणत्वादेव इति खलु. जगत् विलक्षणचेतनप्रकृतिकं न भवति इत्येव खलु अभिप्रायः स्यात्. जगत् स्वविलक्षणचेतनप्रकृतिकं न भवति इत्येव खलु अभिप्रायः स्यात्. परन्तु विलक्षणप्रकृतिकं भवति इत्यत्र कश्चित् दृष्टान्तः दर्शितः. दृश्यते तु इत्यत्र गोमयात् वृष्टिको जायते, पुरुषात् केशवमादीनि जायन्ते इत्यादौ विलक्षणप्रकृतिकत्वमेव स्थापितम् इति कृत्वा बाधः तत्र प्रदर्शितः भवति. एवं शब्दादपि बाधः, शब्दस्तु अभ्युच्चयोक्तिः इति पूर्वम् उक्तं, न च शब्दादपि बाधः प्रमाणान्तरेण बाधः, एवम् अनेनापि दृष्टान्तसत्त्वेन बाधः इति कृत्वा तदनुमानं दूषितं भवति एतावता ग्रन्थजातेन. भवतु, अनुमानं दूषितं भवति चेदपि तर्काप्रतिष्ठानात् इति पुनराशङ्का स्यात्. यदि तर्हि तर्काप्रतिष्ठानादन्यथानमेयमिति चेत् एवमप्यविमोक्षप्रसङ्गः इति भगवान् सूत्रकारः. यदि भवन्तः तत्र बाधं प्रदर्शयन्ति तर्हि तस्यैव तस्य अप्रतिष्ठितत्वात् अन्यथापि अनुवातुं शक्यते इति यदि शङ्का स्यात् तर्हि तथा शङ्का तथा शङ्का न कर्तव्या, अनिर्मोक्षप्रसङ्गः इति. अतः तर्काप्रतिष्ठानादिति सूत्रं तु महत् महाविषयञ्च. तत्र च कथञ्चिदपि पदच्छेदः कर्तुं शक्यते, कथञ्चिदपि युक्तयः वक्तुं शक्यन्ते. पूर्वोक्तानां सर्वासामपि युक्तीनाम् अत्रैव परीक्षा कर्तव्या इति बह्व्यः रीतयः सन्ति. तर्कस्य अप्रतिष्ठितत्वम् इति कुत्र दोषः इत्यपि च निर्णेयं. तर्कस्य अप्रतिष्ठितत्वं पूर्वपक्षे दोषो वा सिद्धान्ते दोषो वा. यदि पूर्वपक्षी अपि किञ्चिदनुमानम् आचक्षेत, सिद्धान्ती अपि तत्र दोषं प्रदर्शयेत्, तर्हि अनयोर्मध्ये तर्कस्य अप्रतिष्ठितत्वं कुत्र दोषः इति निर्णयावसरे श्रुत्यनुगृहीतस्तर्कः प्रमाणम्. श्रुत्यनुग्रहविहीनस्तु तर्कः न प्रमाणम्. यतः तर्कः द्विविधः, एकः व्यवहारेण स्थाप्यते, अपरस्तु श्रुत्या अनुगृह्यते. यथा प्रवतोऽन्यमान्दोमादित्यादौ तु व्यवहारेण स्थाप्यते सः तर्कः. अत्र प्रबोधसम्प्रसादयोरनन्वागतत्वम् इत्यादि तर्कस्तु व्यभिचारी अवस्थाद्वयेन असंस्पृष्टः आत्मा इति तर्कस्तु श्रुत्या अनुगृहीतः. तदुभया अनुग्रहशून्यस्तु तर्कः अप्रतिष्ठितः. एवञ्च सः यस्मिन् पक्षे अस्ति सः पक्षः दुष्टः. सिद्धान्ते तु श्रुत्यनुग्रहः वर्तते इति कृत्वा तत्र सिद्धान्तिनः तर्कः ग्राह्यः इति भेदः भवति. ततश्च तर्कस्य अप्रतिष्ठितत्वमिति पूर्वपक्षे एव दोषः. अन्यथानुमेयम् इति चेत् तर्हि अनिर्मोक्षप्रसङ्गः. अनिर्मोक्षप्रसङ्गः इत्युक्तौ दोषाद् निर्मोक्षो न भवति, मोक्षाभावप्रसङ्गः इति बहुविधव्याख्यानात् कथञ्चिदपि अयं तर्कः अत्र नानेयः. विलक्षणयोः कार्यकारणभावः नास्ति इति तर्कः न प्रतिष्ठितः न वा अनुमानसाधकः इति.
इति कृत्वा प्रमाणानुग्रहको न भवति इति कृत्वा विलक्षणादपि चेतनात् ब्रह्मणः विलक्षणमेव कार्यं जगत् उत्पद्यते. अतः स तस्य जगत्कारणत्वात् जगदभिन्ननिमित्तोपादानत्वात् जगदात्मकत्वात् अद्वितीयत्वं सिद्ध्यति. अद्वितीयत्वे सिद्धे सर्वेषां वेदान्तानाम् अद्वितीये ब्रह्मणि समन्वयोऽपि सिद्ध्यति प्रवादितो भवति. సభాసదుల సౌకర్యం కోసం ఒకటి రెండు నిమిషాలు మాత్రం న్యాయంగా సమీక్షా ప్రసంగాలు రేపు సాయంకాలం జరుగుతాయి. శాస్త్రార్థ సభకి అనుగుణం కాకపోయినా మాకు ఏమీ తెలియలేదు అంటారు కదా అనే ఉద్దేశంతో రెండు నిమిషాలు మాత్రం ప్రసంగించదలుచుకున్నాను. బ్రహ్మసూత్ర భాష్యం శారీరక మీమాంసా శాస్త్రం అంటారు. వేదవ్యాసాచార్యులు రాసినటువంటి 555 సూత్రాలు. దానికి భగవత్పాద శంకరాచార్యుల వారు భాష్యం రాశారు. ఆ భాష్యాన్ని ఆధారంగా తీసుకుని విచారణ సాగింది. దీనిలో ప్రధానమైన విచారణ ఏమిటి అంటే మనం ఈ ప్రపంచం అంతా కనిపిస్తోంది కదా దీనికి కారణం ఏమిటి? ఏదో ప్రధానం నుంచి ప్రపంచం పుట్టింది, పరమాణువుల నుంచి ప్రపంచం పుట్టింది, ఏదో స్వభావవాదం చేస్తాము అనేటువంటి పూర్వపక్షాలన్నీ కాకుండా బ్రహ్మమే ఈ జగత్ కారణము అనేది వేదాంతం యొక్క సిద్ధాంతం. అయితే బ్రహ్మ చేతన స్వభావం కదా, ఈ జగత్ అంతా అచేతనంగా ఉంది, ఈ రెండింటికి కార్యకారణ భావం ఎలాగా? చేతనమైన బ్రహ్మ ఈ అచేతనమైన ప్రపంచానికి కారణమవుతుందా అనేది ప్రశ్న. విలక్షణమైంది కనుక తనలాంటి వస్తువు మామూలుగా మన భాషలో మాట్లాడుకుంటే బెండ విత్తనం వేస్తే బీరకాయ మొలుస్తుందా అంటే రాదు కదా, ఏ విత్తనమో ఆ చెట్టే మొలుస్తుంది. అలాగే చేతనమైన వస్తువు నుండి చేతనం పుట్టాలి కానీ అచేతనం ఎట్లా పుడుతుంది, బ్రహ్మ నుండి ప్రపంచం ఎలా పుడుతుంది అనేది ఒక ప్రశ్న. అసలు ఈ ప్రశ్న ఎందుకు అంటే అన్ని ఉపనిషత్తులకి కూడా అద్వితీయమైన బ్రహ్మయందే సమన్వయము అనేది మొట్టమొదటిలో ప్రతిజ్ఞ చేయబడింది. ఆ సమన్వయం ఇప్పుడు పోతుంది, ఇది అనుమానం చేత ఆ సమన్వయానికి విరోధాన్ని ఆశంకించవచ్చు అనేది ప్రశ్న. సుదీర్ఘమైన విచారణ చేసిన తర్వాత లౌకికమైన యుక్తులు కూడా చూపించి చేతనము నుండి అచేతనము పుట్టచ్చు, అచేతనము నుండి చేతనం కూడా పుట్టచ్చు. మనకి తెలిసిన ఉదాహరణలు ఏమిటి అంటే మనిషి చేతనుడు, మనిషికి గోళ్ళు కేశములు మొదలైన అచేతన పదార్థాలు మనిషిలోంచి పుడుతున్నాయి. కాబట్టి చేతనంలోంచి అచేతనం పుట్టకూడదు అనే నియమం లేదు. అలాగే అచేతనం నుండి చేతనం పుట్టవచ్చు అనే దానికి ఉదాహరణ గోమయ దృష్టిక ఉత్పత్తి. ఏదైనా ఒక పేడ వేస్తే దానిలోంచి పురుగులు వస్తాయి, పేడ అచేతనం పురుగులు చేతనం, అంచేత అచేతనంలోంచి చేతనములు పుడుతున్నాయి, చేతనములోంచి అచేతనములు పుడుతున్నాయి. అంచేత లోక వ్యవహారం ఇలా ఉంది. పైగా మనం మూర్చ పొందినప్పుడు కానీ లేదా స్వప్నం పొందినప్పుడు కానీ చైతన్యము అనేది మనకి తెలియబడదు. అప్పుడు చైతన్యం ఉందా లేదా అనేది కూడా బహుశా విచారణ చేసి అక్కడ చైతన్యం ఉంది కానీ మనకి తెలియటం లేదు, అజ్ఞానం కారణం. అలాగే అనేక పూర్వపక్షాలు చేసి ముక్తానామకి పునరుత్పత్తి ప్రసంగ అని ఒక దోషం చెప్పారు. ఇలా కనుక ప్రారంభించినట్లయితే ముక్తి పొందిన వాళ్ళు కూడా మళ్ళీ పుట్టాల్సి వస్తుంది అని అంటే ముక్తి పొందిన వాళ్ళ విషయంలో అజ్ఞానం నశించిపోతుంది, అజ్ఞానం ఉంటే మళ్ళీ పుడుతుంది, అజ్ఞానం లేకపోతే మళ్ళీ పుట్టుక కుదరదు. అనేక రకాల పూర్వపక్షాలు చేశారు. దానిలో అన్ని పూర్వపక్షాలకి సమాధానాలు చెప్పి మొత్తం మీద ఈ ప్రపంచానికి అంతటికీ బ్రహ్మమే కారణము అనే మాట చెప్పారు. అయితే ఈ ప్రపంచం అంతా కూడా చేతనమే అందిస్తే పోలేదా? ఇంక ఇంత విచారణ ఎందుకు? ప్రపంచం అంతా అచేతనము, బ్రహ్మ చేతనము అని చెప్పి చేతనంలోంచి అచేతనం పుట్టదు అని అడిగి ఈ ప్రశ్నకి అవకాశం లేకుండా ప్రపంచం అంతా చేతనమే అనేద్దాము అని అంటే శృతి విరోధిస్తుంది. విజ్ఞానంజ అవిజ్ఞానంజ అనే మాటలో ఇది విజ్ఞానము అవిజ్ఞానము రెండు మాటలు వాడారు. కాబట్టి కొంత చేతనము కొంత అచేతనము, ఈ అన్నిటికీ కూడా చేతనమే కారణం. సత్యం అమృతం సత్యం అమృతం. ఈ ప్రపంచము చేతనము అచేతనము అనేటువంటి ఎన్ని రకాల తేడాలతో కనిపించినా ఇదంతా కూడా చిట్టు చివరికి బ్రహ్మమే బ్రహ్మాత్మమే. కాబట్టి అన్ని వేదాంత వాక్యాలకి అన్ని ఉపనిషత్తులకి పరబ్రహ్మందే తాత్పర్యము సమన్వయము అనేటువంటి సిద్ధాంతం పూర్తిగా స్థాపించవచ్చు. దీనిలో ఏ అనుమానాలు లేదు. అనుమానం చెప్పినప్పుడు అనుమానం మీద దోషాలు చెప్పాలి, అది ఇటు పూర్తి టెక్నికల్ టర్మ్స్. అసిద్ధి వాద అనేటువంటి దోషాలంటే అనుమానానికి ఆ హేతువు మీరు చెప్పిన పక్షముందు లేదు అనేటువంటి దోషం ఒకటి, లేదా మీరు సాధించదలుచుకున్న సాధ్యం ఆ పక్షముందు లేదు అనేటువంటి దోషం ఒకటి. ఇలాంటి అనుమానం చోత ఏ పూర్వపక్షం చేశారో ఆ అనుమానం అసిద్ధి రూపమైన దోషము, బాధం అనేటువంటి దోషం కష్టము. కాబట్టి అనుమానం దుర్బలం. ఏ అనుమానం దుర్బలం అవుతుంది, ఏ అనుమానం ప్రబలమవుతుంది, మీరు ఊహిస్తారు మేము ఊహిస్తాం, ఏ ఊహించడం కరెక్ట్,
ప్లేటర్లు వాదించుకునేటప్పుడు కూడా ఆయన ఆయన యుక్తులతో ఆయన చెప్తారు, కౌంటర్ పార్ట్లో ఇంకోటి చెప్తారు. దీనికి జడ్జి గారు నిర్ణయం చేసేటప్పుడు ఏం చేయాలి అంటే ఎక్కడ సాక్ష్యాధారాలు బలంగా ఉంటాయో వారి వాదం కరెక్ట్ అంటే. అలాగే మన విషయంలో ఇద్దరూ తర్కం చూపించినా ఎక్కడ శృతి యొక్క అనుగ్రహం ఉంటుందో ఆ తర్కం ప్రబలం. శృతి అనుగ్రహం లేకుండా కేవలం వ్యవహారంలోనూ లోక వ్యవహారాన్ని బట్టి చెప్పే అనుమానాలు దుర్బలములు. కాబట్టి శృతి అనుగ్రహీతమైన తర్కమే ప్రబలము. అలాంటి తర్కం కనుక చెప్పినట్లయితే మనకేమీ ఇబ్బంది ఉండదు. కాబట్టి మీరు చెప్పినటువంటి ఆక్షేపాలు నిలబడేవి కాదు. చేతనమైన బ్రహ్మే ఈ జగత్తుకి కారణము. కాబట్టి ఆ బ్రహ్మయందే ఉపనిషత్తులన్నిటికీ సమన్వయము అనే విషయంలో ఎటువంటి సందేహం లేదు అనేటువంటి విషయాన్ని సంక్షిప్తంగా మీకు తెలియజేశాను. మళ్ళీ దాని అంతర్ని అనువాదం చేయాలంటే చాలా టైం పడుతుంది. ఇప్పటికే సమయం చాలా తక్కువ కనుక దాన్ని మానేసి ఇదానీ వ్యాకరణ శాస్త్రే వాక్యార్థ ఇదానీ జగమిషవ కేసన్ సంతి చేత్ తరిగి తేషాం అవకాశ ఆదవ కల్పనీయ ఇచ్చి అస్తి విచార అత వ్యాకరణే అర్థహోరాత్మకే కాలే వ్యాకరణ విచారం.